श्री अष्टलक्ष्मी ध्यानम्। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानिसङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः। चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके। खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं। कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानिसङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्विताम्। परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः। बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थिताम्। ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारीभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानिसङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे अष्टबाहुयुतां देवीं। सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानिसङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत्। धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्विताम् अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये। चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलां। ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं। पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां। परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं। सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलां। अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं। कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां। मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां। श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके। खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके। राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम्। अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं। दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां। ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां। चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। द्विभुजां च द्विनेत्रां च साभयां वरदान्वितां पुष्पमालाधरां देवीम् अम्बुजासनसंस्थितां पुष्पतोरणसंयुक्तां प्रभामण्डलमण्डितां सर्वलक्षणसंयुक्तां सर्वाभरणभूषितां पीताम्बरधरां देवीं मुकुटीचारुबन्धनां सौन्दर्यनिलयां शक्तिम् आदिलक्ष्मीमहं भजे। जटामुकुटसंयुक्तां स्थिरासनसमन्वितां। अभयं कटकं चैव पूर्णकुम्भं करद्वये कञ्चुकं सन्नवीतं च मौक्तिकं चापि धारिणीं दीपचामरहस्ताभिः सेवितां पार्श्वयोर्द्वयोः बालसेनानि सङ्काशां करुणापूरिताननां महाराज्ञीं च सन्तान लक्ष्मीमिष्टार्थसिद्धये चतुर्भुजां महालक्ष्मीं गजयुग्मसुपूजितां पद्मपत्राभनयनां वराभयकरोज्ज्वलाम् ऊर्ध्वं करद्वये चाब्जं दधतीं शुक्लवस्त्रकं पद्मासने सुखासीनां गजलक्ष्मीमहं भजे। किरीटमुकुटोपेतां स्वर्णवर्णसमन्वितां सर्वाभरणसंयुक्तां सुखासनसमन्वितां परिपूर्णं च कुम्भं च दक्षिणेन करेण तु चक्रं बाणं च ताम्बूलं तदा वामकरेण तु शङ्खं पद्मं च चापं च कुण्डिकामपि धारिणीं सकञ्चुकस्तनीं ध्यायेत् धनलक्ष्मीं मनोहरां वरदाभयसंयुक्तां किरीटमुकुटोज्ज्वलाम् अम्बुजं चेक्षुशालिं च कदम्बफलद्रोणिकां पङ्कजं चाष्टहस्तेषु दधानां शुक्लरूपिणीं कृपामूर्तिं जटाजूटां सुखासनसमन्वितां सर्वालङ्कारसंयुक्तां सर्वाभरणभूषितां मदमत्तां मनोहारी रूपां धान्यश्रियं भजे। अष्टबाहुयुतां देवीं सिंहासनवरस्थितां सुखासनां सुकेशीं च किरीटमुकुटोज्ज्वलां श्यामाङ्गीं कोमलाकारां सर्वाभरणभूषितां खड्गं पाशं तदा चक्रमभयं सव्यहस्तके खेटकं चाङ्कुशं शङ्खं वरदं वामहस्तके राजरूपधरां शक्तिं प्रभासौन्दर्यशोभितां हंसारूढां स्मरेद्देवीं विजयां विजयप्रदे। अष्टबाहुयुतां लक्ष्मीं सिंहासनवरस्थितां तप्तकाञ्चनसङ्काशां किरीटमुकुटोज्ज्वलां स्वर्णकञ्चुकसंयुक्तां सन्नवीततरां शुभाम् अभयं वरदं चैव भुजयोः सव्यवामयोः चक्रं शूलं च बाणं च शङ्खं चापं कपालकं दधतीं धैर्यलक्ष्मीं च नवतालात्मिकां भजे। चतुर्भुजां द्विनेत्रां च वराभयकरान्विताम् अब्जद्वयकरां भोजाम् अम्बुजासनसंस्थितां ससुवर्णघटोराभ्यां प्लाव्यमानां महाश्रियं सर्वाभरणशोभान्यां शुभ्रवस्त्रोत्तरीयकां चामरग्रहनारिभिः सेवितां पार्श्वयोर्द्वयोः आपादलम्बिवसनां करण्डमुकुटां भजे। इति श्री। अष्टलक्ष्मीध्यानं सम्पूर्णम्।